अथ ध्यानम् उद्यादादित्यसङ्काशम् पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्दभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तद्रस्तं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणं परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते नारायणात् विधिर्जातो जातो नारायणात् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षान् नारायण नमोऽस्तु ते नारायण उपास्य स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायणत्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोभासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवादीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्त्रारास्ति त्वदन्यन्य हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेवार्घ्यो दयालूनां त्वमग्रणीः दयानीयो मदन्योऽस्ति तव गोत्रजगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् तौषधस्य वृदोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यगोत्रपापेभ्य स्त्रादास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमदः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीकृत्यदि सर्वदा एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेत्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुदिं जपेत् पुनर्नारायणं जाप्यं सङ्घलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्घलितं दुदत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वज्जापादिकं कुर्यात् एतत् सङ्घलितं शुभं सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्
इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रदत्नेन गोपयेत् साधये सुधीः यत्रैतत् पुस्तकं तिष्ठेल् लक्ष्मीनारायणात्मकं भूतपैशाच वेदाल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यदर्वरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्।